विकारगतः स्मरण सोऽजन्मन् प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान् धात्रीं समस्तजगतां करुणागचित्ताम् प्रातर्भजामि भुजगाभरणां पर्णां श्रीदक्षिणां ललितवाललतां सपर्णाम् कारुण्यपूर्णनयनां नगराजकन्यां धन्यां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवाललकालहस्ताम् त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां शोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य सपश्येत् कालिकापदम् प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान् धात्रीं समस्तजगतां करुणागचित्ताम् प्रातर्भजामि भुजगाभरणां पर्णां श्रीदक्षिणां ललितवाललतां सपर्णाम् कारुण्यपूर्णनयनां नगराजकन्यां धन्यां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवाललकालहस्ताम् त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां शोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य सपश्येत् कालिकापदम् प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान् धात्रीं समस्तजगतां करुणागचित्ताम् प्रातर्भजामि भुजगाभरणां पर्णां श्रीदक्षिणां ललितवाललतां सपर्णाम् कारुण्यपूर्णनयनां नगराजकन्यां धन्यां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवाललकालहस्ताम् त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां शोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य सपश्येत् कालिकापदम् प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान् धात्रीं समस्तजगतां करुणागचित्ताम्
प्रातर्भजामि भुजगाभरणां पर्णां श्रीदक्षिणां ललितवाललतां सपर्णाम् कारुण्यपूर्णनयनां नगराजकन्यां धन्यां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवाललकालहस्ताम् त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां श्लोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य सपश्येत् कालिकापदम् प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान धात्रीं समस्तजगतां करुणागचित्ताम् प्रातर्भजामि भुजगाभरणां पर्णां श्रीदक्षिणां ललितवाललतां सपर्णाम् कारुण्यपूर्णनयनां नगराजकन्यां धन्यां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवाललकालहस्ताम् त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां श्लोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य सपश्येत् कालिकापदम् प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान धात्रीं समस्तजगतां करुणागचित्ताम् प्रातर्भजामि भुजगाभरणां पर्णां श्रीदक्षिणां ललितवाललतां सपर्णाम् कारुण्यपूर्णनयनां नगराजकन्यां धन्यां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवाललकालहस्ताम् त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां श्लोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य सपश्येत् कालिकापदम् प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान धात्रीं समस्तजगतां करुणागचित्ताम् प्रातर्भजामि भुजगाभरणां पर्णां श्रीदक्षिणां ललितवाललतां सपर्णाम् कारुण्यपूर्णनयनां नगराजकन्यां धन्यां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवाललकालहस्ताम्
त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां श्लोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य सपश्येत् कालिकापदम् प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान धात्रीं समस्तजगतां करुणाकचित्ताम् प्रातर्भजामि भुजगाभरणां पर्णां श्रीदक्षिणां ललितवाललतां सपर्णां कारुण्यपूर्णनयनां नगराजकन्यां धनां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवाललकालहस्तां त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां श्लोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य सपश्येत् कालिकापदम् प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान धात्रीं समस्तजगतां करुणाकचित्ताम् प्रातर्भजामि भुजगाभरणां पर्णां श्रीदक्षिणां ललितवाललतां सपर्णां कारुण्यपूर्णनयनां नगराजकन्यां धनां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवाललकालहस्तां त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां श्लोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य सपश्येत् कालिकापदम् प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान धात्रीं समस्तजगतां करुणाकचित्ताम् प्रातर्भजामि भुजगाभरणां पर्णां श्रीदक्षिणां ललितवाललतां सपर्णां कारुण्यपूर्णनयनां नगराजकन्यां धनां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवाललकालहस्तां त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां श्लोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य सपश्येत् कालिकापदम्
प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान् धात्रीं समस्तजगतां करुणाकचित्ताम् प्रातर्भजामि भुजगाभरणां पर्णां श्रीदक्षिणां ललितवाललतां सपर्णां कारुण्यपूर्णनयनां नगराजकन्यां धन्यां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवाललकालहस्तां त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां श्लोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य सपश्येत् कालिकापदम् इति श्री काली प्रातः स्मरण स्तोत्रम्।